एकवीरः शतघोषेना अजयत्साकमेन्द्रः सङ्क्रन्दनेन निमिखेण जिष्णुना जुत्कारेण दुश्चवनेन दृष्णुना तदिन्द्रेण जयत तत्सहध्वञ्जोदो नर एको हस्तेन वृष्णा स एको हस्तैः स नेखङ्गेभिर्वशे सगो सृष्टा स युद्ध इन्द्रो गणेन सगो सृष्टजित् सोमपाबाहुषर्जुग्रधन्वा प्रतिहिताभिरस्त बृहस्पते परिधीया रथे न रक्षोः मित्रान् अपवादमानः प्रभञ्जन्त सेनाः प्रवृणो जोधा जयन्नस्माकमेद्यमिता रथानां बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजे सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जयत्रमिन्द्ररथमा तिष्ठ गोवित गोत्रभेदं गोवेदं वज्रवाहञ्जयन्तमधुम प्रमृणन्तमोजसा हेमघो सजाता अनुवेदयध्वमिन्द्रघो सखायो अनुसखो रवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वेरः शतमन्योरिन्द्रः दुश्चवनः प्रपना खाडयुध्योस्माकघो सेना अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतेनाञ्जयन्तेनां मरुतो जन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञः आदित्यानां मरुता भूषर्ध उग्रम् महामनसां भुवनस्य वानाङ्गोघो देवानां जयता मोदस्थात उद्धरेखयमघवन्नायुधान्युत्सत्त्वनां मामकानां मनाघोषे उद्भृत्रहन्वाजिनां वाजिनान्युद्धृतानां जयताञ्जन्तो गोकाः अस्माकमिन्द्रः संवृते खुद्वजे क्वस्माकञ्जा इखवस्ता जयन्तो अस्माकं वीरा उत्तरे भवन्तस्मात् ओ देवा अवताहवेको अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यव्ये परेः अभिप्रेः निर्दहहृत्सोषोकैरन्धेन मित्रास्तमसा सचन्ताम् अवसृष्टा परापतशरव्ये ब्रह्म सघोषिते गच्छा मित्रान् प्रपद्यस्व मामीखान् कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तो बाहवो नादृख्या जथा सथ असौ जासेना मरुतः परेखामभ्येतेन ओजसा स्पर्धमाना ताङ्गो हततमसा पव्रतेन जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ते कुमारविशिखा इव
तन्न इन्द्रो बृहस्पतिरादिते शर्म जक्षतो विश्वाः शर्म जक्षतो मर्माणि